अस्य श्रीशालिग्रामस्तोत्रमन्त्रस्य श्रीभगवान् ऋषिः नारायणो देवता अनुष्टुप्छन्दः श्रीशालिग्रामस्तोत्रमन्त्रजपे विनियोगः। युधिष्ठिर उवाच श्रीदेवदेव देवेश देवतार्चनमुत्तमम् तत्सर्वं श्रोतुमिच्छामि ब्रूहि मे पुरुषोत्तम। श्रीभगवानुवाच गण्डक्यां चोत्तरे तीरे गिरिराजस्य दक्षिणे 10 योजन विस्तीर्णा महाक्षेत्रवसुन्धरा। शालिग्रामो भवेद्देवो देवी द्वारावती भवेत् उभयोः सङ्गमो यत्र मुक्तिस्तत्र न संशयः। शालिग्रामशिला यत्र यत्र द्वारावती शिला उभयोः सङ्गमो यत्र मुक्तिस्तत्र न संशयः। आजन्मकृतपापानां प्रायश्चित्तं य इच्छति शालिग्रामशिलावारि पापहारि नमोऽस्तु ते। अकालमृत्युहरणं सर्वव्याधिविनाशनम् विष्णोः पादोदकं पीत्वा शिरसा धारयाम्यहम्। शङ्खमध्ये स्थितं तोयं भ्रामितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यादिकं दहेत्। स्नानोदकं पिबेन्नित्यं चक्राङ्कितशिलोद्भवम् प्रक्षाल्य इति तत्तोयं ब्रह्महत्यां व्यपोहति। अग्निष्टोमसहस्राणि वाजपेयशतानि च सम्यक् फलमवाप्नोति विष्णोर्नैवेद्यभक्षणात्। नैवेद्ययुक्तां तुलसीं च मिश्रितां विशेषतः पादजलेन विष्णोः योष्णाति नित्यं पुरतो मुरारेः प्राप्नोति यज्ञायुतकोटिपुण्यम्। खण्डिता स्फुटिता भिन्ना अग्निदग्धास्तथैव च शालिग्रामशिला यत्र तत्र दोषो न विद्यते। न मन्त्रः पूजनं नैव न तीर्थं न च भावना न स्तुतिर्नोपचारश्च शालिग्रामशिलार्चने। ब्रह्महत्यादिकं पापं मनोवाक्काय सम्भवम् शीघ्रं नश्यति तत्सर्वं शालिग्रामशिलार्चनात्। नानावर्णमयं चैव नानाभोगेन वेष्टितम् तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्। नारायणोद्भवो देवश्चक्रमध्ये च कर्मणा तथा वरप्रसादेन लक्ष्मीकान्तं वदाम्यहम्। कृष्णे शिलातले यत्र सूक्ष्मं चक्रं च दृश्यते सौभाग्यं सन्ततिं धत्ते